यस्यां हिरण्यं प्रभूतं गावो दासोऽश्वान् विन्देयं पुरुषान् अहम्। यः शुचिप्रयतो भूत्वा जुयुयादाज्यमन्वहम्। सूक्तं पञ्चदशश्च श्रीकामः सततं जपेत्। पद्मानने पद्म ऊरु पद्माक्षी पद्मसंभवे तन्मे भजसि पद्माक्षी येन सौख्यं लभाम्यहम्। अश्वदायै गोदायै धनदायै महाधने धनं मे लभतां देवी सर्वकामांश देहि मे। पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्वं। पुत्रं पौत्रं धनं धान्यं हस्तश्वादिगवेरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मे। धनम् अग्नि धनं वायु धनं सूर्यो धनं वसु धनम् इन्द्रो बृहस्पति वरुणं धनमस्तु मे। वैनतेय सोमं पीब सोमं पीबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः। न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत्। सरसीजनीलये सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यं। विष्णुपत्नीं क्षमां देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमामि अच्युतवल्लभां। महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। आनन्दः कर्दमः श्रीदः चिक्लीत इति विश्रुतः ऋषयः श्रियः पुत्राश्च श्रीदेवी देवता मता। ऋणरोगादिदारिद्र्य पापक्षुत् अपमृत्यवः भवशोकमनस्तापा नश्यन्तु मम सर्वदा। श्रीवर्चस्वम् आयुष्यम् आरोग्यम् अविदाशोभमानं महीयते। धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः इति ऋग्वेदोक्तं श्रीसूक्तं।